पुरुषाय च नमो भूताय च प्रहिताय च नमो निषण्डिने च धिमते च नमस्तीक्ष्णे च बुधिने च नमः स्वायुधाय च सुदन्वने च नमः स्वज्याय च पथ्याय च नमः काव्याय च वीर्याय च नमः सूर्याय च शरस्याय च नमो भाव्याय च वैशन्ताय च नमः पूज्याय च भक्त्याय च नमो वश्याय च भक्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वाच्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च नमः साम्राय च गुणाय च नमः संज्ञाय च पशुपतये च नमः रुद्राय च देवाय च नमो अग्रे भगाय च मूने भगाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः पाराय नमः